Ram Ram Ram. Shri Gurubhyo Namaha. We'll start the revision. Whoever wants to recite, please raise your hands. I think they have to. We'll start the revision from 76. Jayanti Ramesh has raised the hand first. I'll ask her. கேக்குறதம்மா பாரதி, நான் பேசுறது? கேக்குறது. ஓ, நீங்கள்லாம் பேசுறது தான் எனக்கு கொஞ்சம் கேட்கல. 1 minute. I'll adjust. குருரேவகதிஹி சொல்லிடுங்கம்மா பாரதி அப்படியே. ஒரு நிமிஷம் நான் வரேன். गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो. Start அம்மா. Okay, we'll start from 76. Jayanti Ramesh. நமஸ்காரம் மாமி. நமஸ்காரம்மா. ஒரு 2 ஸ்லோகம் சேர்ந்தாப்புல சொல்லுங்கம்மா, சரியா? 76. ஓகே மாமி. கதௌ வாசாலோபி प्रकटमणिमञ्जीरनिनदैः सदैवानन्दार्द्रान् विरचयति वाचय्यमजनान् प्रकृत्या तेषोणच्छविरपि च कामाक्षि चरणः मनीषा नैर्मल्यं कथमिव नृणां मां सलयते. Continue. Next shloka. चलतृष्णावीची परिचलनपर्या कुलतया मुहुर्भ्रान्तस्तान्तः परमशिववामाक्षि परवान् तितीर्षुः कामाक्षि प्रचुरतरकर्माम्बुधिममुं कदाहं लप्स्येते चरणमणिस्वेतुङ्गिरिसुते. Jayanti Ramesh, if it is needed, I'll call you as a panelist, okay? I'll ask you to repeat for the new shlokas, okay? Okay, mami. Okay. சரி, உமாதேவி சொல்லுங்க. உமாதேவி. विशुष्यन्तां प्रज्ञासरिति दुरितग्रीष्मसमयप्रभावेण क्षीणे सति मम मनः केकिनिषुचा त्वदीयः कामाक्षि स्फुरितचरणाम्भोदमहिमा नभो मासाटोपम् नगपति सुते किन्न कुरुते. Next shloka. विनम्रमणा. Should I? Next participant, ma. Nirmala Srinivas. Okay. विनम्राणां चेतो भवनवलिभिः सीम्निचरणः प्रदीपे प्राकाशं ददति तव निर्दूतितमसि असीमा कामाक्षि स्वयमलघु दुष्कर्मलहरी विगुणन्ति शान्तिं शलभ परिपाटीव भजते. Next shloka, next participant. राम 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 विराजन्ती शुक्तिः
नखकिरणमुक्तामणिततेः विपत्पाथोराशौ तरिरपि नराणां प्रणमतां त्वदीयः कामाक्षि ध्रुवमलघुवह्निर्भववने मुनीनां ज्ञानाग्नेः अरणिरयमङ्घ्रिर्जयते. Next one, next shloka. राम राम नमस्ते चलो. समस्तैः संसेव्यः सततमपि कामाक्षि विबुधैः स्तुतो गन्धर्वस्त्री सुललितविपञ्ची कलरवैः भवत्या बिन्दानः भवगिरिकुलञ्जृम्बिततमो बलद्रोही मातः चरणपुरुहूतो विजयते. Good. 82. Next participant. राम राम मामी. राम राम. चलो. वसन्तं भक्तानामपि मनसि नित्यं परिलसद्धनच्छायापूर्णं शुचिमपि नृणापशमनं नखेन्दुज्योत्स्नाभिः शिशिरमपि पद्मोदयकरं ममाम कामाक्ष्याः चरणमधिकाश्चर्यचर्करणम्. Next shloka, 83. ಶಾಂತಿ. ನಮಸ್ಕಾರ ಮಾಮಿ. ನಮಸ್ಕಾರ Next ಮಾಮಿ. participant. चलो. चलो. ಕವೀಂದ್ರಾನಾಂನಾ ಪಣಿತಿ ಗುಣಸೀದೃಕ್ಪೃತವಚಗ ಪ್ರಪಂಚ ವ್ಯಾಪಾರ ಪ್ರಕಟನ ಕಲಾ ಕೌಶಲ ನಿಧಿ ಅತ ಕುರ್ವನ್ ಅನಭ್ಯಂ ಸನಕ ಪೃಗ ಮುಖ್ಯೈ ಮುನಿಜನೈಃ ನಮಸ್ಯ ಕಾಮಾಕ್ಷ್ಯಾಃ ಶರಣ ಪರಮೇಷ್ಠಿ ವಿಜಯತೆ. 84. This was the last shloka we have taught before. ಗೀತಾ ಕೃಷ್ಣಮೂರ್ತಿ. हरि ओम भगिनी, नमस्कारः. हरि श्री ओम. गुरु राम राम. श्री गुरुभ्यो नमः. भवत्या कामाक्षी स्फुरितपदपङ्केरुह भुवा परागाणां पूरैः परिहृतकलङ्कव्यतिकरैः नतानामामृष्टे हृदयमुकुरे निर्मलरुचि प्रसन्ने विशेषं प्रतिफलति विश्वं गिरिसुते. Good. We'll move on to the new shloka, 85th shloka. Now, Jayanti Ramesh, can you repeat, ma? Jayalakshmi Kirtivasan is also available. She is Is also there? She Okay. is joined. I'll just message her. I will message her. Like இது feeble கேக்குறதுமா இங்க இந்த அப்படியா? I don't have the speaker, separate speaker, so little bit feeble கேக்குறது கொஞ்சம் கத்தி சொல்லணும் பாரதி. Otherwise இது மெசேஜ் பண்றேன் நான் அவளுக்கு. சரி. Okay. We'll start now. Tavatrastam. तवत्रस्तं 2 times, ma. तवत्रस्तं Padat. पादात् पादात् Tavatrastam padat. तवत्रस्तं पादात् तवत्रस्तं पादात् Kisalayam. किसलयं किसलयं
अरण्यान्तरम् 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 अगात् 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 किसलयमरण्यान्तरमगात् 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 तवत्रस्तं पादात् किसलयमरण्यान्तरमगात् तव त्रस्तं पादात् किसलयमरण्यान्तरमगात् तव त्रस्तं पादात् किसलयमरण्यान्तरमगात् परं रेखारूपम् परं रेखारूपं परं रेखारूपं कमलं कमलं कमलम् अमुमेव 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 आश्रितमभूत् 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 कमलममुमेवाश्रितमभूत् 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 परं रेखारूपं कमलममुमेवाश्रितमभूत् परं रेखारूपं कमलममुमेवाश्रितमभूत् परं रेखारूपं कमलममुमेवाश्रितमभूत् जितानां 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 कामाक्षि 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 जितानां कामाक्षि जितानां कामाक्षि जितानां कामाक्षि द्वितयमपि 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 युक्तं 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 परिभवे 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 जितानां कामाक्षि द्वितयमपि युक्तं परिभवे जितानां कामाक्षि द्वितयमपि युक्तं परिभवे जितानां कामाक्षि द्वितयमपि युक्तं परिभवे विदेशे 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 वासो वा वासो वा वासो वा शरणगमनम् शरणगमनं शरणगमनं वानिजरिपोः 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 शरणगमनौ वानिजरिपोः शरणगमनौ वानिजरिपोः शरणगमनौ वानिजरिपोः विदेशे वासो वा
शरणगमनं वा निजरिपोः विदेशे वासो वा शरणगमनौ वा निजरिपोः विदेशे वासो वा शरणगमनौ वा निजरिपोः. Okay. Now, Bharati, you can repeat the 2 lines. Okay. Come back. Tavatrastam padat kisalayamaranyantaramagat param rekharupam kamalamamumevashritamabhut. तवत्रस्तं पादात् किसलयमरण्यान्तरमगात् परं रेखारूपं कमलममुमेवाश्रितमभूत्. तवत्रस्तं पादात् किसलयमरण्यान्तरमगात् परं रेखारूपं कमलममुमेवाश्रितमभूत्. जितानां कामाक्षि द्वितयमपि युक्तं परिभवे विदेशे वासो वा शरणगमनं वा निजरिपोः. जितानां कामाक्षि द्वितयमपि युक्तं परिभवे विदेशे वासो वा शरणगमनं वा निजरिपोः. जितानां कामाक्षि द्वितयमपि युक्तं परिभवे विदेशे वासो वा शरणगमनं वा निजरिपोः. Recite the full shloka, Bharati. तवत्रस्तं पादात् किसलयमरण्यान्तरमगात् परं रेखारूपं कमलममुमेवाश्रितमभूत्. जितानां कामाक्षि द्वितयमपि युक्तं परिभवे विदेशे वासो वा शरणगमनं वा निजरिपोः. Now, Jayanti, you can recite the full shloka, ma. Okay, ma'am. तवत्रस्तं पादात् किसलयमरण्यान्तरमगात् परं रेखारूपं कमलममुमेवाश्रितमभूत्. जितानां कामाक्षि द्वितयमपि युक्तं परिभवे विदेशे वासो वा शरणगमनं वा निजरिपोः. Okay, good. We will move on to the 86th shloka now. Jayanti, you can repeat. Okay. Grihitva गृहीत्वा गृहीत्वा याथार्थ्यं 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 निगमवचसां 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 देशिककृपा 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 गृहीत्वा याथार्थ्यं निगमवचसां देशिककृपा गृहीत्वा याथार्थ्यं निगमवचसां देशिककृपा गृहीत्वा
याथार्थ्यं निगमवचसान्देशिककृपा कटाक्षार्क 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 ज्योति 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 ज्योतिषमित शमित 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 ममता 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 बन्धतमसः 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 कटाक्षार्कज्योतिषमितममता बन्धतमसः कटाक्षार्कज्योतिषमितममता बन्धतमसः कटाक्षार्कज्योतिषमितममता बन्धतमसः यतन्ते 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 कामाक्षि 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 प्रतिदिवसम् प्रतिदिवसं प्रतिदिवसम् अन्तः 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 द्रढयितुम् द्रढयितुं द्रढयितुं प्रतिदिवसमन्तर्द्रढयितुम् प्रतिदिवसमन्तर्द्रढयितुं प्रतिदिवसमन्तर्द्रढयितुं यतन्ते कामाक्षि प्रतिदिवसमन्तर्द्रढयितुम् यतन्ते कामाक्षि प्रतिदिवसमन्तर्द्रढयितुं यतन्ते कामाक्षि प्रतिदिवसमन्तर्द्रढयितुं त्वदीयम् त्वदीयं त्वदीयं पादाब्जम् पादाब्जं पादाब्जं सुकृत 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 परिपाकेन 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 सुजनाः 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 त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजनाः त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजनाः त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजनाः. Okay. Bharati, you can repeat 2 lines now. गृहीत्वा याथार्थ्यं निगमवचसान्देशिककृपा कटाक्षार्कज्योतिः शमितममता बन्धतमसः गृहीत्वा याथार्थ्यं निगमवचसान्देशिककृपा शमिततममता बन्धतमसः गृहीत्वा याथार्थ्यं निगमवचसान्देशिककृपा
कटाक्षाकज्योतिषमिततममत मताबन्धतमसः Repeat once more. गृहीत्वा याथार्थ्यं निगमवचसान्देशिककृपाकटाक्षाकज्योतिषमिततममताबन्धतमसः Okay. यतन्ते कामाक्षि प्रतिदिवसमन्तर्द्रढयितुं त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजनाः यतन्ते कामाक्षि प्रतिदिवसमन्तर्द्रढयितुं त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजनाः यतन्ते कामाक्षि प्रतिदिवसमन्तर्द्रढयितुं त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजनाः Recite this shloka fully. गृहीत्वा याथार्थ्यं निगमवचसान्देशिककृपाकटाक्षाकज्योतिषपिततममताबन्धतमसः यतन्ते कामाक्षि प्रतिदिवसमन्तर्द्रढयितुं त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजनाः Vijayalakshmi is there? No. Jayalakshmi is Vijayalakshmi joined. Kirtivasan, are you there? Huh? She's not there. Okay, fine. Jayanti Ramesh, you can recite the full shloka now. Yes, mommy. गृहीत्वा याथार्थ्यं निगमवचसान्देशिककृपाकटाक्षार्कज्योतिषमितममताबन्धतमसः यतन्ते कामाक्षि प्रतिदिवसमन्तर्द्रढयितुं त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजनाः. Okay, good. Next shloka, 87th shloka. Bharati, you can repeat now. जडानां अप्यम्ब स्मरणसमये त्वच्चरणयोः जडानामप्यम्ब स्मरणसमये त्वच्चरणयोः जडानामप्यम्ब स्मरणसमये त्वच्चरणयोः जडानामप्यम्ब स्मरणसमये त्वच्चरणयोः भ्रमन्मन्थ क्ष्माभृत् घुमुघुमित सिन्धु प्रतिभटाः भ्रमन्मन्थ
भ्रमन्मन्तक्ष्माभृत् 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 घुमुघुमित सिन्धुप्रतिभटाः घुमुघुमित सिन्धुप्रतिभटाः घुमुघुमित सिन्धुप्रतिभटाः भ्रमन्मन्तक्ष्माभृत् घुमुघुमित सिन्धुप्रतिभटाः भ्रमन्मन्तक्ष्माभृत् घुमुघुमित सिन्धुप्रतिभटाः भ्रमन्मन्तक्ष्माभृत् घुमुघुमित सिन्धुप्रतिभटाः प्रसन्नाः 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 कामाक्षि कामाक्षी कामाक्षी प्रसभमधर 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 स्पन्दनकलाः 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 प्रसभमधर स्पन्दनकलाः प्रसभमधर स्पन्दनकलाः प्रसभमधर स्पन्दनकलाः प्रसन्नाः कामाक्षि प्रसभमधर स्पन्दनकलाः प्रसन्नाः कामाक्षी प्रसभमधर स्पन्दनकलाः प्रसन्नाः कामाक्षी प्रसभमधर स्पन्दनकलाः भवन्ति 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 स्वच्छन्दं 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 भवन्ति स्वच्छन्दं भवन्ति स्वच्छन्दं भवन्ति स्वच्छन्दं प्रकृति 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 परिपक्वा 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 भणितयः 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 प्रकृति परिपक्वा भणितयः प्रकृति परिपक्वा भणितयः प्रकृति परिपक्वा भणितयः भवन्ति स्वच्छन्दं प्रकृति परिपक्वा भणितयः भवन्ति स्वच्छन्दं प्रकृति परिपक्वा भणितयः भवन्ति स्वच्छन्दं प्रकृति परिपक्वा भणितयः. Now Jayanti Ramesh, you can repeat 2 lines. Yes, ma'am. जडानामप्यम्ब स्मरणसमये त्वच्चरणयोः भ्रमन्मन्थक्ष्माभृद्घुमुघुमित सिन्धुप्रतिभटाः जडानामप्यम्ब स्मरणसमये त्वच्चरणयोः भ्रमन्मन्थक्ष्माभृद् घुमुघुमितसिन्धुप्रतिभटाः भ्रमन्मन्थक्ष्माभृद् घुमुघुमितसिन्धुप्रतिभटाः जडानामप्यम्ब स्मरणसमये त्वच्चरणयोः
भ्रमन्मन्थक्ष्माभृत् घुमुघुमितसिन्धु प्रतिभटाः प्रसन्नाः कामाक्षि प्रसभमधरस्पन्दनकलाः भवन्ति स्वच्छन्दं प्रकृतिपरिपक्वा भणितयः प्रसन्ना कामाक्षि प्रसभमधरस्पन्दनकलाः भवन्ति स्वच्छन्दं प्रकृतिपरिपक्वाः भणितयः प्रसन्नाः कामाक्षि प्रसभमधरस्पन्दनकलाः भवन्ति स्वच्छन्दं प्रकृतिपरिपक्वाः भणितयः Bhavanti, you should not pull it long, okay? Bhavanti swat, like that you should tell. Huh? Okay, okay, ma'am. Okay. You can recite the full shloka now, Majayanti. Okay. जडानामप्यम्ब स्मरणसमये त्वच्चरणयोः भ्रमन्मन्तक्ष्माभृत् घुमुघुमित सिन्धु प्रतिभटाः प्रसन्नाः कामाक्षि प्रसभमधरस्पन्दनकलाः भवन्ति स्वच्छन्दं प्रकृतिपरिपक्वाः भणितयः जडानामप्यम्ब स्मरणसमये त्वच्चरणयोः भ्रमन्मन्थक्ष्माभृत् घुमुघुमित सिन्धु प्रतिभटाः प्रसन्नाः कामाक्षि प्रसभमधरस्पन्दनकलाः भवन्ति स्वच्छन्दं प्रकृतिपरिपक्वाः भणितयः. Okay, good. Bharati, you can recite the same shloka once. जडानामप्यम्ब स्मरणसमये त्वच्चरणयोः भ्रमन्मन्तक्ष्माभृत् घुमुघुमितसिन्धुप्रतिभटाः प्रसन्नाः कामाक्षि प्रसभमधरस्पन्दनकलाः भवन्ति स्वच्छन्दं प्रकृतिपरिपक्वा भणितयः. Okay, we'll move on to the 88th shloka. Bharati, you can repeat now. वहन्नपि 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 अश्रान्तम् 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 वहन्नप्यश्रान्तम् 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 मधुरनिनदम् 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 हंसकमसौ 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 वहन्नप्यश्रान्तम् मधुरनिनदम् हंसकमसौ वहन्नप्यश्रान्तम् मधुरनिनदं हंसकमसौ वहन्नप्यश्रान्तं मधुरनिनदं हंसकमसौ तमोबाधः तमो तमो और तमे में
तमोवाधः मा ओ Oh, the script तमेवाधः says Tamevadaha. सारी करेक्ट तमेवाधः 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 कर्तुं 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 तमेवाधः कर्तुं तमेवाधः कर्तुं तमेवाधः कर्तुं किमिव यतते किमिव यतते किमिव यतते केलिगमने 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 तमेवाधः कर्तुं किमिव यतते केलिगमने तमेवाधः कर्तुं किमिव यतते केलिगमने तमेवाधः कर्तुं किमिव यतते केलिगमने भवस्यैव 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 आनन्दम् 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 भवस्यैवानन्दम् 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 विदधदपि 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 कामाक्षि चरणः कामाक्षि चरणः कामाक्षि चरणः भवस्यैवानन्दम् विदधदपि कामाक्षि चरणः भवस्यैवानन्दम् विदधदपि कामाक्षि चरणः भवस्यैवानन्दम् विदधदपि कामाक्षि चरणः भवत्याः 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 तद्रोहम् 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 भगवती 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 किमेवं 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 वितनुते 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 भगवति किमेवं वितनुते भगवति किमेवं वितनुते भगवति किमेवं वितनुते भवत्यास्तद्रोहम् भगवति किमेवं वितनुते भवत्यास्तद्रोहम् भगवति किमेवं वितनुते भवत्यास्तद्रोहम् भगवति किमेवं वितनुते. Recite the full story. Oh, now 2 lines repetition, no? Okay, Jayanti, you can repeat now. Vahannapyashrantam madhuraninadam hamsakamasau tamevadhah kartum kimiva yatate keligamane. वहन्नप्यश्रान्तं मधुरनिनदं हंसकमसौ तमेवाधः कर्तुं किमिव यतते केलिगमने. वहन्नप्यश्रान्तं
भवन्नप्यश्रान्तं मधुरनिनदं हंसकमसौ तमेवाधः कर्तुं किमिव यतते केलिगमने भवस्यैवानन्दं विदधदपि कामाक्षि चरणः भवत्यास्तद्रोहं भगवति किमेवं वितनुते भवस्यैवानन्दं विदधदपि कामाक्षि चरणः भवत्यास्तद्रोहं भगवति किमेवं वितनुते भवस्यैवानन्दं विदधदपि कामाक्षि चरणः भवत्यास्तद्रोहं भगवति किमेवं वितनुते. Recite once full shloka, only once. Huh? Okay. वहन्नप्यश्रान्तं मधुरनिनदं हंसकमसौ तमेवाधः कर्तुं किमिव यतते केलिगमने भवस्यैवानन्दं विदधदपि कामाक्षि चरणः भवत्यास्तद्रोहं भगवति किमेवं वितनुते. Okay, good. Bharati, you can recite once. वहन्नप्यश्रान्तं मधुरनिनदं हंसकमसौ तमेवाधः कर्तुं किमिव यतते केलिगमने भवस्यैवानन्दं विदधदपि कामाक्षि चरणः भवत्यास्तद्रोहं भगवति किमेवं वितनुते. Now what I'll do, whatever I've taught today, I'll tell once. After that, I'll ask whoever has raised the hands, whoever has not told before first revisions, I'll ask them to tell the whatever new shlokas, whatever I taught today. I'll tell once. After that, for 10 minutes, we will revise the same 5 shlokas, whatever has been taught today. Okay? 80. Okay, எவ்வளவு ஸ்லோகம் ஆயிருக்கு? 85. Only 4 shlokas we've taught, no? Yes, mommy. ஆமா. Okay, we'll revise that. Otherwise, the revision will be very less for the last 4 shlokas. Okay. तवत्रस्तं पादात् किसलयमरण्यान्तरमगात् परं रेखारूपं कमलममुमेवाश्रितमभूत् जितानां कामाक्षि द्वितयमपि युक्तं परिभवे विदेशे वासो वा शरणगमनं वा निजरिपोः गृहीत्वा याथार्थ्यं निगमवचसान्देशिककृपाकटाक्षार्क ज्योतिषमित ममता बन्धतमसः यतन्ते कामाक्षि प्रतिदिवसमन्तर्द्रढयितुं त्वदीयं पादाब्जं
सुकृतपरिपाकेन सुजनाः जडानामप्यम्ब स्मरणसमये त्वच्चरणयोः भ्रमन्मन्थक्ष्माभृद्घुमुघुमित सिन्धुप्रतिभटाः प्रसन्नाः कामाक्षि प्रसभमदरस्पन्दनकलाः भवन्ति स्वच्छन्दं प्रकृतिपरिपक्वा भणितयः वहन्नप्यश्रान्तं मधुरनिनदं हंसकमसौ तमेवाधः कर्तुं किमिव यतते केलिगमने भवस्यैवानन्दं विदधदपि कामाक्षि चरणः भवत्यास्तद्रोहं भगवति किमेवं वितनुते. I can now call out. Now whoever has not recited at the starting, you can raise your hands now. We'll call out the names. Srilata. Namaste. 85 சொல்லுங்கம்மா. तवत्रस्तं पादात् किसलयमरण्यान्तरमगात् परं रेखारूपं कमलममुमेवाश्रितमभूत् जितानां कामाक्षि द्वितीयमपि युक्तं परिभवे विदेशे वासो वा शरणगमनं वा निजरिपोः. Next participant, the same Shlokama, Bharati. धन्यवाद. Tripura Sundari. हरि ओम माता. तवत्रस्तं पादात् किसलयमरण्यान्तरमगात् परं रेखारूपं कमलममुमेवाश्रितमभूत् जितानां कामाक्षि द्वितीयमपि युक्तं परिभवे विदेशे वासो वा शरणगमनं वा निजरिपोः. Good. 86. धन्यवाद. Next participant. Ramamani. नमस्ते भगिनी. नमस्ते अम्मा. चलो. गृहीत्वा यथार्थ्यं निगमवचसां देशिककृपा कटाक्षार्क ज्योतिष शमितममतां बन्धतमसः यतन्ते कामाक्षि प्रतिदिवसमन्तर्दडियुतं त्वदीयं पादाब्जं त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजनाः. By practice you get it. Okay. Next participant, same shloka. In this second line, first line last word and the second line full. This has to be recited continuously. But controlling of breath was difficult for me at that time, so I stopped wherever we can stop. So if you are able to control your breath, you can tell the full word Samastapadam. Okay? Tell. धन्यवाद. The same shloka. 86. Next participant.
नमस्ते भगिनी। नमस्ते अम्मा चलो। गृहीत्वा यादाद्यं निगमवचसं देशिककृपाकटाक्षकर्ज्योतिष शमितममताबं दतमसः यतन्ते कामाक्षि प्रतिदिवसमं दृढायितं त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजनाः. Okay, we'll move on to the next shloka. Slightly Thank you, have Bhagwan. you all have to practice this shloka. Next participant ma. हरि ओम लक्ष्मी भगिनी। रामसुब्रह्मण्यम। चलो हरि ओम। जडानां मप्यम्ब मरणसमये त्वच्चरणयोः भ्रमन्मन्तक्ष्माभृत् घुमुघुमितसिन्धु प्रतिभटाः प्रसन्नाः कामाक्षि प्रसभमदरस्पन्दनकलाः भवन्ति स्वच्छन्दं प्रकृतिपरिपक्वा भणितयः. Good. Same shloka. One participant. पद्मा श्रीनिवास। नमस्ते भगिनि। नमस्ते चलो। जडानामप्यम्बस्मरणसमये त्वञ्चरणयोः भ्रमन्मन्तक्ष्माभृत् दुमुघुमितसिन्धुः प्रतिभटाः प्रसन्नाः कामाक्षि प्रसभमधरस्पन्दनकलाः भवन्ति स्वच्छन्दं प्रकृतिपरिपक्वा भणितयः. Okay, you have to practice a little. Okay, 88th shloka. वसंता राजन। Yes, ma. Am I audible, ma? Am I audible, ma? Yes. Okay, okay. Jananamapyam. இல்லம்மா next shloka சொல்லுங்கம்மா. வசந்தா ராஜன் next shloka சொல்லுங்க. वहन्नप्यशान्तं मधुरनिध பத்மா ஸ்ரீனிவாஸ் நீங்க ஏற்கனவே சொல்லியாச்சு இல்லையம்மா. வசந்தா ராஜன் சொல்லுங்க. இப்ப வசந்தா ராஜன் தானே பாரதி. அன்மியூட்ல சொல்லிட்டு இருக்கேன், மியூட்ல சொல்லிட்டு இருக்கேன்னு நினைச்சேன். சரி ஓகே சொல்லுங்க. वहन्नप्यश्रान्तं मधुरनिनदं हंसकमसौ तमेवागः कर्तुं किमिव यतते केलिगमने भवस्यैवानन्दं विदददपि कामाक्षि चरणः भवत्यास्तद्रोहं भगवति किमेवं वितनुते. Okay, one more participant, the same shloka. शालिनी श्रीराम। Shalini, are you there? வரலன்னா அடுத்த participant. रामस्वामी। वहन्नप्यश्रान्तं मधुरनिनदं हंसकमसौ तमेवादः कर्तुं किमिव यतते केलिगमने भवस्यैवानन्दं विददधपि कामाक्षि चरणः भवत्यास्तद्रोहं भगवति किमेवं वितनुते. Good. Okay. Thank you, ma'am. Mostly 3 more classes we should be able to finish this Padaravinda Shatakam and 12 shlokas remaining. I'm thinking of taking only 4 shlokas so that we can have the revision at the end like this also. So many participants can 102 இருக்கு. recite. என்னம்மா? 102 or 103 இருக்கு ஸ்லோகங்கள் மொத்தம். Oh, okay. I forgot. Usha Ramaswamy.
சரி, எல்லாரும் உடனே மியூட் பண்ணிட்டுருங்கம்மா அவங்கள. ஓகேயா? All of you mute yourself. Okay, we'll meet in the next class. I think it's not 3 shlokas, one, right. So, okay, I'll try to finish within 3 classes. If not possible, 4 classes. Okay, you all practice. Then we'll be giving a gap of 2 months or so to start the next Shatakam. Okay, we'll finish off the class today. बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनूमत्स्मरणात् भवेत् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शरणं प्रपद्ये. जय सीताराम. Ram Ram Ram. ಧನ್ಯವಾದः ಭಗಿನಿ. ಧನ್ಯವಾದಗಳು. Next week we'll meet. We'll meet next week, okay?